अन्नपूर्णे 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 सदापूर्णे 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 शङ्करप्राणवल्लभे is one word. शङ्करप्राण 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 वल्लभे वल्लभे वल्लभे. We'll join. शङ्करप्राणवल्लभे शङ्करप्राणवल्लभे शङ्करप्राणवल्लभे. ज्ञानवैराग्यसिद्ध्यर्थम् is also one word. We'll split and learn. ज्ञानवैराग्य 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 सिद्ध्यर्थम् सिद्ध्यर्थम् सिद्ध्यर्थम्. We'll join. ज्ञानवैराग्यसिद्ध्यर्थम् ज्ञानवैराग्यसिद्ध्यर्थम् ज्ञानवैराग्यसिद्ध्यर्थम्. भिक्षां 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 देहि च देहि च देहि च पार्वती. पार्वती पार्वती. Here dehi and parvati ends with a hrasva. Full line. अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे. अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे. अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे. ज्ञानवैराग्यसिद्ध्यर्थम् भिक्षां देहि च पार्वती. ज्ञानवैराग्यसिद्ध्यर्थम् भिक्षां देहि च पार्वती. ज्ञानवैराग्यसिद्ध्यर्थम् भिक्षां देहि च पार्वती. It's tune. अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे. अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे. अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे. ज्ञानवैराग्यसिद्ध्यर्थम् भिक्षां देहि च पार्वती. ज्ञानवैराग्यसिद्ध्यर्थम् भिक्षां देहि च पार्वती. ज्ञानवैराग्यसिद्ध्यर्थम् भिक्षां देहि च पार्वती. Full shloka. अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे. ज्ञानवैराग्यसिद्ध्यर्थम् भिक्षां देहि च पार्वती. अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे. ज्ञानवैराग्यसिद्ध्यर्थम् भिक्षां देहि च पार्वती. अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे. ज्ञानवैराग्यसिद्ध्यर्थम् भिक्षां देहि च पार्वती.